नमस्सर्वेभ्यः। श्रीमद्भगवद्गीतायाः मम जीवने गाढप्रभावः इत्यस्मिन् विषये वक्तुकामास्मि। वेदान्तस्य रचनासु श्रीमद्भगवद्गीता अतीव सुलभा। गीतायाः अध्यायेषु 12 भक्तियोगः संक्षिप्तः। तत्र अन्ते विद्यमानाः 8 श्लोकाः सारभूताः। तत्रापि 15 श्लोकः शान्तिप्रदानः इति मम अभिप्रायः। आम्, भगवता कृष्णेन बोधितायाः गीतायाः श्लोकेषु बहवः मनुष्याणां स्वाभाविकचरणानि अपि क्षणमात्रेण विपर्यासं कर्तुं प्रभावशीलाः भवन्ति। तेषु एकः श्लोकः मम जीवने अधुना अपि प्रबलः अस्ति। यदा प्रथमवारं मया एषः श्लोकः पठितः तदा एतदेव मम चिन्तने आगतम्। अहो, यदि पूर्वमेव एतं श्लोकम् अहं पठितवती स्यात् तर्हि मम जीवनं कोलाहलं रहितम् अभविष्यत् इति। मित्राणि, सः श्लोकः एषः: यस्मान्नो द्विजते लोको लोकान्नो च यः हर्षामर्षभयोद्वेगैः मुक्तो यः स च मे प्रियः। अस्मिन् श्लोके भगवान् कृष्णभक्तः कथम् आचरेत् इति स्वयं वर्णयति। यः मनुष्यः सांसारिकविषयैः विलोडितः न भवति, यस्य प्रवृत्तया अन्ये जनाः आकुलाः न भवन्ति, यः सन्तोषासूयत्राससंक्षोभैः रहितः भवति, सः एव कृष्णस्य प्रियभक्तः इति। अस्तु, एतत् किमर्थं मुख्यं भवति? यदि अस्माकं दैनन्दिनजीवने प्रति क्रोधस्य, द्वेषस्य, दुःखस्य, निराशयाः च गाढावलोकनं कुर्मः तर्हि सर्वेषां मूलकारणं तु उद्वेजितं वचनं वा उद्वेजितं आचरणं वा निश्चयेन भवति। अतः एव अस्य श्लोकस्य प्रथम-द्वितीयपादयोः आचरणं कुर्मः चेदेव विश्वशान्तिं साधयामः। अन्ये सद्गुणाः स्वयमेव अस्मासु आविर्भवन्ति। अस्तु, कथम् आचरणीयम्? श्रवणमात्रेण एषः तु अतीव सुलभः इति भासते, किन्तु आचरणे आनेतव्यं चेत् अभ्यासः करणीयः इति मम अनुभवः। कथम् अभ्यासः क्रियते इति वदामि। प्रथमा बिन्दु: येन केनापि सत्कार्यं क्रियते चेत् तस्य प्रशंसा अननुसूयया असंवृतहृदयेन करणीया। यथा गुणदोषो बुधो गृह्णन् इन्दुक्ष्वेडा विवेश्वरः शिरसि धार्यते पूर्वं परं कण्ठे नियच्छति। शिवः तु सुन्दरं चन्द्रं मूर्ध्नि धृत्वा सर्वत्र प्रकटयति, किन्तु कालहालविषं तु स्वस्य ग्रीवायाम् एव नियमनं करोति।
अस्माभिः अपि तथैव आचरणीयम्। द्वितीया बिन्दु, यावत् शक्यं मौनम् आचरेत्। एतत्तु मम कृते बहु कठिनम् अस्ति, किन्तु बहु मुख्यमपि अस्ति। यदि अनावश्यं मुखं न उद्घाटयामः चेत् अस्माकमपि अन्येषाम् अपि आकुलत्वं न भवति। तृतीया बिन्दु, कदाचित् अन्येषु पृष्ठस्तु सत्सु कुटिप्पणी दातव्या, तर्हि द्वित्रिवारं विमर्शनं कृत्वा अतीव माधुर्येण करणीया। यतोहि लक्ष्मीर्वसति जिह्वाग्रे, जिह्वाग्रे मित्रबान्धवाः, बन्धनं चैव जिह्वाग्रे, जिह्वाग्रे मरणं ध्रुवम् इति वयं सर्वे जानीमः एव। चतुर्थी बिन्दु, यत्किमपि वयं कुर्मः सर्वं कृष्णार्पणं कुर्मः। भगवान् अपि भगवद्गीतायां वारं वारं सर्वकर्मफलत्यागं करोतु इति बोधितवान्। तथा कुर्मः चेत् सुखं वा दुःखं वा अस्मान् न पीडयति। एतेषां नियमानां पालनं तु कृष्णस्य पूर्ण अनुग्रहेण एव वयं कर्तुं शक्नुमः। भगवान् तु अन्तिम अध्याये तु उक्तवान्, सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज, अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। ओम तत्सत्। कृष्णार्पणमस्तु। धन्यवादाः।